नमुं यमिनां मन्दस्मिताद्रमुचे त्वत्संस्कारान् विधातुमुत्सुकीहे यदुवंशाचार्यत्वात् सुनिभृतमिदमार्य कार्यमिति कथयन् गर्गो निर्गत पुलकश्चक्रे तव साग्रजस्य नामानि कतमस्य नाम कुर्वे सहस्रनाम्नो ह्यनन्तनाम्नो वा इति नूनं गर्गमुनिश्चक्र तव नाम नाम रहसि विभो कृषिधातुनकाराभ्यां सत्तानन्दात्मतां किला बिलपत् जगदकर्षित्वम् वा कथय दृशिः कृष्ण नाम ते व्यतनोत् अन्यां नाम भेदान् व्याकुर्वन् अग्रजे च रामादीन् अतिमानुषानुभावम् जगद त्वाम् अप्रकाशयन् पित्रे स्निह्यति यस्तव पुत्रे सणमायिकैः पुनः शोकैः दृह्यति यः स तु नश्येदिति अवदत्ते मखत्वमऋषिवर्यः जेष्यति बकुतर दैत्यान् निजबन्धु निज बन्धु लोकमलपदम् श्रोष्यति सुविमलकीर्तेरस्येति भवद्विभूतिमृषिरुचे अमुनैव सर्वदुर्गम् तरितास्तकृतास्तमत्र तिष्ठद्वम् हरिरेवेत्य न पण्त्यादि त्वाम वर्णयत्स मुनिः गर्गेत निर्गतेऽस्मिन् नन्दित नन्दादि नन्द्यमानस्त्वम् करुणो निर्गमय श्रीमरुत्पुरादीश श्रीहरये नमः गोपिका जीवनस्मरणं गोविन्द गोविन्द